वरुणाय नमः समर्पयामि ओम वरुणाय नमः आचमनीयं समर्पयामि ओम वरुणाय नमः वस्त्रं समर्पयामि ओम वरुणाय नमः पूरीतं समर्पयामि ओम वरुणाय नमः पुष्टाङ्करेशमे ईश्वरेकं सर्वभूतानां ताभिहोपत्पदेश्रियं समर्पयामि ओम वरुणाय नमः समर्पयामि ओम वरुणाय नमः पाणि समर्पयामि ओम वरुणाय नमः वरुणाय नमः वरुणाय नमः पतेपते नमः अपांपतये नमः स्वरूपिणे नमः मकरवाहनाय नमः पश्चिमाधिपतये नमः समुद्रराजाय नमः जलाधिपतये नमः पाशहस्ताय नमः वरुणमूर्तये नमः नाम पूजा समर्पयामि ओम वरुणाय नमः धूर्पतं धूर्पतञ्जोऽस्मान् धूर्पतितं धूर्पयं पयं धूर्वामः ओम वरुणाय नमः भट्टं निर्वृतिं पशोविष्टमह्यमावह जीवनं च दिशो दिशा वरुणाय नमः दीपं दर्शयामि ओम वरुणाय नमः नैवेद्यार्थे ओम वरुणाय नमः नैवेद्यं समर्पयामि पूजा संपूर्णार्थे दक्षिणां च समर्पयामि ओम वरुणाय नमः विश्वतो विश्वतो हस्तमुद विश्वदस्तात् सम्बाहुभ्यां नमति सम्पतत्रेत्यावापुचिते जनगन्धेन देयः ओम वरुणाय नमः ओम वरुणाय नमः ओम वरुणाय नमः ओम वरुणाय नमः पाशमस्पदवाकमं विमध्यमग्रश्रधाय अथा वयमादित्यव्रते तवानागसो विदे स्यामा समर्पयामि अनेन पूजाराधने वर्णप्रियतां कलशस्य मुखे समाश्रितः मूले तत्तस्तुतो ब्रह्मा मध्ये गणास्पदाः कुशोदसागराः सर्वे सप्तद्वीपा वसुन्धरा गृहे ओरचगिरुहे तस्सामेव धर्मणः अङ्गैः सहिताः सर्वे कलशन्तु समाश्रिताः आयान्तु देवपूजार्थं सुरदक्षयकारकाः सर्वे समुद्रा सरितस्तीर्थानि जगदानताः गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे चन्द्रिका देवी कलशेऽस्मिन् सन्निधिं कुरु सहस्राक्षः सहस्रपात् सभूमिं विश्वतोऽत्र अत्यतिष्ठद्दशाङ्कुलम् ॐ तीर्थराजाय नमः ॐ तीर्थराजम् आवाहयामि ॐ भुवातीर्थराजम् आवाहयामि ॐ सुभातीर्थराजम् आवाहयामि ॐ भूर्भुवस्सुवः तीर्थराजम् आवाहयामि स्थापयामि पूजयामि आवाहितो भव संस्थापितो भव सन्निहितो भव ओम आम्रेयो यं रं लं वं शं शं सः ओम आम्रेयो यं रं लं वं शं शं हंसः तीर्थराजस्य जीवस्य स्थितः ओम आम्रेयो यं रं लं वं शं शं हंसः राजस्य सर्वेन्द्रियाणि प्राणमनश्चक्षुश्रोत्रजिह्वा प्राणाः इहैवागत्यस्वस्ति सुखञ्चिरं तिष्ठन्तु स्वाहा पुनरस्मात् पुनः प्राणमियनो देहि भोगं योगश्येम सुखञ्चरं विनोदये प्रजानस्वस्ति आत्मने नमः दलितं समर्पयामि त्वम् आकाशात्मने नमः पुष्पं समर्पयामि तं वायुवात्मने नमः धूपं समर्पयामि तं तेजोमयात्मने नमः दीपं समर्पयामि ममतात्मने नमः नैवेद्यं समर्पयामि
चिदम् अस्तु ॐ सहस्रशीर्षः पुरुषः सहस्राक्षसहस्रपात् स्वभूमिं विश्वतो कृत्वा अद्य तिष्ठन्दशानुकुलम् तीर्थराजाय नमः आवाहयामि यद्भुतयच्च भव्यम् उपागतत्वस्येषाणः यदन्तेनातिरोहति तीर्थराजाय नमः आसनं समर्पयामि ॐ एतावानस्य महिमा अभोज्यायाकृष्टपौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि तीर्थराजाय नमः पाद्यं समर्पयामि ॐ त्रिपादोर्ध्वमुदयः पुरुषः पादोस्तेह भवान् पुनः ततो विश्वं जग्रामत् शासनामशने अभि तीर्थराजाय नमः अर्घ्यं समर्पयामि ॐ तस्माद्विराजजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्दो विमतो पुरः तीर्थराजाय नमः आचमनं समर्पयामि ॐ यत्पुरुषेण हविषा देवायज्ञमतन्मत वसन्तो अस्यासीनाज्यम् भीष्मविद्मः शरद्धविः तीर्थराजाय नमः स्थानं समर्पयामि ॐ सप्तास्यासन्परिधयः त्रिसप्तसमिधव्रताः देवायज्ञं तन्वानाः अबद्धन् पुरुषं पशुम् तीर्थराजाय नमः वस्त्रं समर्पयामि ॐ परियज्ञं परहिषिप्रौ छन्द पुरुषं चातमग्रतः तेन देवा अयचन्द आध्याविषयश्चये तीर्थराजाय नमः उपपीतं समर्पयामि ॐ तस्माद्यज्ञात् सर्वहुतः संहृतं वृषभाज्यम् पशूकस्ताकश्चक्रे कालव्यान् आरण्यान् ग्राम्याश्चये तीर्थराजाय नमः आभरणं समर्पयामि ॐ तस्माद्यज्ञात् सर्वहुतः यतस्तामानि जज्ञिरे तस्मात् यतस्तस्मादजायत तीर्थराजाय नमः अर्घ्यं समर्पयामि ॐ अजायन्त येनो भयादतः आपोहयज्ञिरे तस्माज्जाता अजावयः तीर्थराजाय नमः अक्षतान् समर्पयामि ॐ यत्पुरुषं यतथुः कल्पयन् पुनः गौबाहो ताभूलोपादामुच्येते तीर्थराजाय नमः पुष्पाणि समर्पयामि ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैष्यः बद्धागुं शूद्रो अजायत तीर्थराजाय नमः धूपम् आघ्रापयामि ॐ चन्द्रमा मनसो जातः सूर्यो अजायत वायुरजायत तीर्थराजाय नमः समर्पयामि ॐ ताभ्या आसीदन्तरिक्षम् शीर्ष्णाद्यौ समवर्तत तद्भ्यां भूमिर्दिशस्त्रोत्रात् तथा लोकागो
ॐ वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु काले सर्वाणि रूपाणि विजित्य धियः नामानि कृत्वाभिवदनयदास्ते तीर्थराजाय नमः नीराजनं समर्पयामि ॐ धाता पुरस्ताद्यमुदाजहार चन्द्रविद्वान् प्रतिषष्टतस्रः त एवं विद्वानमृत इह भवति नान्यपन्थायनाय विद्यते तीर्थराजाय नमः मन्त्रपुष्पाञ्जलिं समर्पयामि ॐ यज्ञेन तदेवाः तानि धर्माणि प्रथमान्यासन् ते हनागं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः तीर्थराजाय नमः नमस्कारान् समर्पयामि तद्विष्णोः परमं पदं तदा पश्यन्ति सूर्यः दिवीव चक्षुराततं तद्विद्वाः सविपन्यवो जाग्रमां सत्सन्दते विष्णो यत् परमं पदं प्रार्थनां समर्पयामि अनेन कृता पूजाराधय तीर्थराज प्रियतां तत्सत् आहरणे इदलिंदे जातो Castro. लोकसरस्वत्याय केशवै देवाय नः पन्था तमेवान्मानो याक्रोशन्तो यान्यवत्तिमेवान्यस्मिन् प्रतिशच्च प्रतिष्ठां गच्छन्ति यथा दशशतं शतम् शतायुः पुरुषश्चतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठन्ति यदा शतकुं सहस्रं कुर्वन्त्यथैव
उत्थानकं सहस्रसंहितो वा असौ लोको पुनेन लोकमभिजयति तैषां प्रमीयेत यथा प्राचीयेदं तथैव उत्थानं तद्धितीर्थम् ईशास्माद्वादः भवते ईशो वेति सूर्यः ईशास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य मीमांसा भवति युवास्याच्छादयुवाध्यायकः आशिष्टो दृढिष्ठोपरिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः देशतं मानुष आनन्दः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य तेजेशतं मनुष्यगन्धर्वाणामानन्दः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य तेजेशतं देवगन्धर्वाणामानन्दः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य च कामः तस्य तेजेशतं पितॄणां चिरलोकलोकानामानन्दः स एक आजानजानां देवानामानन्दः श्रोत्रियस्य च कामः तस्य शतमाजानजानां देवानामानन्दः स एकः कर्मदेवानां देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य च कामः तस्य शतं कर्मदेवानां देवानामानन्दः स एको देवानामानन्दः श्रोत्रियस्य च कामः तस्य शतं देवानामानन्दः स एक इन्द्रस्यानन्दः श्रोत्रियस्य च कामः तस्य शतमिन्द्रस्यानन्दः स एको बृहस्पतेरानन्दः श्रोत्रियस्य च कामः तस्य शतं बृहस्पतेरानन्दः स एकः प्रजापतेरानन्दः श्रोत्रियस्य च कामः तस्य शतं प्रजापतेरानन्दः स एको ब्रह्मण आनन्दः श्रोत्रियस्य च कामः तस्य स यश्चायं पुरुषे यश्चासावाधिक्ये स एकः स य एवंवित् अस्मान् लोकार्थेत्य एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति नारायण वासुदेव
नमो
लोकस्पृते लोकस्पृतेन्दरिक्षक्षिते भाजवे भाजवेन्दरिक्षक्षिते लोकस्पृते अन्तरिक्षक्षिते लोकस्पृते लोकस्पृतेन्दरिक्षक्षिते लोकस्पृते लोकं लोकं लोकस्पृते अन्तरिक्षक्षिते लोकस्पृते लोकम् अन्तरिक्षक्षिते लोकस्पृते लोकं लोकं लोकस्पृते लोकस्पृते लोकमस्मै लोकं लोकस्पृते लोकस्पृते लोकमस्मै लोकस्पृत इति लोकस्पृते लोकमस्मै लोकं लोकमस्मै यजमानाय यजमानायास्मै लोकं लोकमस्मै यजमानाय अस्मै यजमानाय यजमानायास्मा अस्मै यजमानाय देहि देहि यजमानायास्मा अस्मै यजमानाय देहि यजमानाय देहि देहि यजमानाय यजमानाय देहि नमो नमो देहि यजमानाय देहि नमः देहि नमो नमो देहि देहि नमः सूर्याय सूर्याय नमो देहि नमः सूर्याय सूर्याय नमो नमः सूर्याय दिवीक्षिते दिवीक्षिते सूर्याय नमो नमः सूर्याय दिवीक्षिते सूर्याय दिवीक्षिते दिवीक्षिते सूर्याय सूर्याय दिवीक्षिते लोकस्पृते लोकस्पृते दिवीक्षिते सूर्याय सूर्याय दिवीक्षिते लोकस्पृते दिवीक्षिते लोकस्पृते लोकस्पृते दिवीक्षिते दिवीक्षिते लोकस्पृते लोकं लोकं लोकस्पृते दिवीक्षिते दिवीक्षिते लोकस्पृते लोकं दिवीक्षिते लोकस्पृते लोकं लोकं लोकस्पृते लोकस्पृते लोकमस्मै लोकं लोकस्पृते लोकस्पृते लोकमस्मै लोकस्पृत इति लोकस्पृते लोकमस्मै लोकं लोकमस्मै यजमानाय यजमानायास्मै लोकं लोकमस्मै यजमानाय अस्मै यजमानाय यजमानायास्मा अस्मै यजमानाय देहि देहि यजमानायास्मा अस्मै यजमानाय देहि यजमानाय देहि देहि यजमानाय देहि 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 सत्कस्प्रैष्या इदं विष्णाउ हो हाय अग्ना
अस्मिन् वसुवसावो धारयन्त्विन्द्रः पूषा वरुणो मित्रो अग्निः इममादित्या उत विश्वे च देवा उत्तरस्मिन् ज्योतिः धारयन्तु अस्य देवा प्रदिशि ज्योतिरस्तु सूर्यो अग्निरुतवाहिरण्यम् सपत्ना अस्मदधारे भवन्तु तमम् लोकमधीरो नाकमधि रोहयेमम् येनेन्द्राय समभर पयांस्युत्तमेन ब्रह्मणा जातवेद तेन त्वमग्न इह वर्धयेमं स जातानां श्रेष्ठ आधेह्येनम् ऐषा यज्ञमुतवर्चो ददेहं रायस्पोषमुत चित्तान्यग्ने सपत्ना अस्मदधारे भवन्तु तमम् नाकमधि रोहयेमम् ब्रह्मीभूतस्य गुरोः आराधने गुरु परम गुरु परमेष्ठी गुरु परात्पर गुरु केशव नारायण माधव गोविंद विष्णु मधुसूदन त्रिविक्रम वामन श्रीधर ऋषिकेश पद्मनाभ दामोदर गुरवः आराधन कर्मणः संपूर्ण फल प्राप्तिरस्तु भवन्तो ब्रुवन्तु ನಾನು ಹೇಳಲಿಲ್ಲ ಸರ್ಜನೆ ಆಗಿತ್ತು ಸಂಸ್ಥಾನ ಆಶೀರ್ವಚನ ಆದಮೇಲೆ ನೀವು ಮೂರು ಪಕ್ಷ ವೇದಿಕೆಗೆ ಸಂಸ್ಥಾನ ಕೊಡ್ತಾರೆ
ಸಾರ್ವತ್ರಿಕ ಮತ್ತು ನಮಸ್ಕಾರ.